वीतय अर्धगो सत्यगो सत्यमृतं वीतये वीतय अर्धगो सत्यम् अर्धगो सत्यगो सत्यमृतमृतगो सत्यम् सत्यमिति सत्यम् ओषधयः प्रतिप्रत्योषधय ओषधयः प्रतिगृह्णीत गृह्णीत प्रत्योषधय ओषधयः प्रतिगृह्णीत प्रतिगृह्णीत गृह्णीत प्रतिगृह्णीताग्निमग्निं गृह्णीत प्रतिगृह्णीताग्निम् गृह्णीताग्निमग्निं गृह्णीत गृह्णीताग्निमेतमेतमग्निं गृह्णीत गृह्णीताग्निमेतम् अग्निमेतमेतमग्निमग्निमेतगो शिवमेतमग्निमग्निमेतगो शिवम् एतगो शिवमेतमेतगो शिवमायन्तमायन्तगो शिवमेतमेतगो शिवमायन्तम् शिवमायन्तमायन्तगो शिवमायन्तमभ्यायन्तगो शिवगो शिवमायन्तमभि आयन्तमभ्यायन्तमायन्तमभ्यत्राभ्यायन्तमायन्तमभ्यत्रा आयन्तमित्यायन्तम् अभ्यत्रात्राभ्यभ्यत्र युष्मान् युष्मानत्राभ्यभ्यत्र युष्मान् अत्र युष्मान् युष्मानत्रात्र युष्मान् युष्मानिति युष्मान् यस्यनु विश्वा विश्वा यस्यनु विश्वा अमतिरमतिर्विश्वा यस्यनु विश्वा अमतिः यस्यन्निति वि अस्यन्नो विश्वा अमतिरमतिर्विश्वा विश्वा अमतिररातिररातिरमतिर्विश्वा विश्वा अमतिररातिः अमतिररातिररातिरमतिरमतिररातिर्निषेदन् निषेदन्नरातिरमतिरमतिररातिर्निषेदन्नो अरातिर्निषेदन्निषेदन्नरातिररातिर्निषेदन्नो नो निषेदन्नरातिररातिर्निषेदन्नः निषेदन्नो नो निषेदन्निषेदन्नो अपापनो निषेदन्निषेदन्नो अपा निषेदन्निति निषेदन्नो नो अपापनो नो अपदुर्मतिन्दुर्मतिमपनो नो अपदुर्मतिम् अपदुर्मतिन्दुर्मतिमपापदुर्मतिगोहनद्धनद्दुर्मतिमपापदुर्मतिगोहनत् दुर्मतिगोहनद्धनद्दुर्मतिन्दुर्मतिगोहनत् दुर्मतिमिति दुहो मतिम् हनदिति हनत् ओषधयः प्रतिप्रत्योषधय ओषधयः प्रतिमोदध्वम् मोदध्वम् प्रत्योषधय ओषधयः प्रतिमोदध्वम् प्रतिमोदध्वम् मोदध्वम् प्रतिप्रतिमोदध्वमेनमेनम् मोदध्वम् प्रतिप्रतिमोदध्वमेनम् मोदध्वमेनमेनम् मोदध्वम् मोदध्वमेनम् पुष्पावतीः पुष्पावतीरेनम् मोदध्वम् मोदध्वमेनम् पुष्पावतीः एनम् पुष्पावतीः पुष्पावतीरेनमेनम् पुष्पावतीः सुपिप्पलाः सुपिप्पलाः पुष्पावतीरेनमेनम् पुष्पावतीः सुपिप्पलाः पुष्पावतीः सुपिप्पलाः सुपिप्पलाः पुष्पावतीः पुष्पावतीः सुपिप्पलाः पुष्पावतीरिति पुष्पावतीः सुपिप्पला इति सुपिप्पलाः अयं वो भोजमयं वो गर्भो गर्भो भोजमयं वो गर्भः वो गर्भो गर्भो वो गर्भ अर्त्विय अर्त्वियो गर्भो वो गर्भ अर्त्वियः गर्भ अर्त्विय अर्त्वियो गर्भो गर्भ अर्त्वियः प्रत्नं रत्नमृत्वियो गर्भो गर्भ अर्त्वियः प्रत्नम् अर्त्वियः प्रत्नं रत्नमृत्विय अर्त्वियः प्रत्नगो सधस्थं रत्नमृत्विय अर्त्वियः प्रत्नगो सधस्थम् प्रत्नगो सधस्थं रत्नं रत्नगो सधस्थमा सधस्थं रत्नं रत्नगो सधस्थमा सधस्थमा सधस्थगो सधस्थमा सदद सददा सधस्थगो सधस्थमा सदत्
सधस्थमिति सधास्थम् आसदत सददासदत् असददित्यसदत् शतमानम् भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ओम् Oh